तरलमधुकृद्वृन्दे वृन्दावनेऽथ मनोहरे पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधरसखो देव श्रीमन् विचेरिथ धारयन् गवलमुरलीवेत्रं नेत्राभिराम तनुद्युतिः विहितजगति रक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न भवौ सम्पत् सम्पूरितं तरुवल्लरी सलिलधरणी गोत्र क्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनादः सञ्चारयन् खलु वासकं क्वचन दिवसे दैत्यं वत्सकृतिं त्वमुदैक्षताः रभसविलसत्पुच्छं विच्चायतोऽस्य विलोकयन् किमपि वलितस्कन्दं रन्ध्रं प्रतीक्षमुदीक्षितं तमथ चरणे बिभ्रत् विभ्रामयन् मुहुरुच्छकैः कुहचन महावृक्षे चिक्षेपित क्षतजीवितम् निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतनजवक्षुण्ण क्षोणीरुपक्षतकानने दिवि परिमिलद्वृन्दाः वृन्दारकाः कुसुमोत्यरैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदाहरे सुरभिलतमामूर्धन् ऊर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तो बालैः सहेलमुदैरयः झटिति धनुजक्षेपेण ऊर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरः सोऽयं नूनं समेति शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पातः पातुं गता भवदादयः चलितगरुतं प्रेक्षामासुर्बकं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरम् पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः स किल निगिलन्नग्निप्रख्यं पुनर्दुतमुद्वमन् दलयितुमगात्रोट्याः कोट्या ददातु भवान् विभो खलजनबिदाचुञ्चू चञ्चू प्रगृह्य ददारतं सपदि सहजां सन्दृष्टुं वा मृतां खलु पूतनाम् अनुजमगमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते तस्मिन् बके सुमनो गणे किरति सुमनो वृन्दं वृन्दावनात् गृहमय्यताः ललितमुरलीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्या आरूढमोदमुदीक्षितः जनितजननीनन्दानन्दः समीरणमन्दिर प्रतितवसुते शौरे दूरीकुरुष्व ममामयान् नारायण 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 नारायण
ನಾರಾಯಣ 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 ನಾರಾಯಣ. ಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು.